नमश्चण्डिकायै नमः। ॐ नमश्चण्डिकायै नमः। ॐ नमश्चण्डिकायै नमः। ऋषिवाच पुरा शुम्भनिशुम्भाभ्यां हशुराभ्यां शचीपते त्रैलक्कं यज्ञभागाश्च रीतामदबलाश्रयात् तावेव शुज्यतां तदवधिकारकं तथैन्दवं कुबेरमतयामञ्च चक्रातिवरुणस्य च तावेव परवनद्धिं च चक्रतु वह्निकर्म च ततो देवा विनिर्धूता भ्रष्टराज्ञा पराजिता ऋताधिकारास्त्रीदशास्त्यव्यं सर्वे निराकृता महाशुराभ्यां तां देवीं स्मन्परन्तपराजितां तयास्माकं वरुदत्त यथा पदसुस्मिताखिला भवतां नाशयिष्यामि तत्क्षणात् परमापदः इति कृत्वा मतिं देवा हिमवन्तं नगेश्वरं जगमुस्तत्तु ततो देवीं विष्णुमायां प्रतिष्ठुः। देवाऊच नमो दिव्यै महादिव्यै शिवायै सततं नमः। नमः प्रकृत्यै भद्रावै नियता प्रणता स्मतां रुद्रावै नमः नित्यावै गौर्यै धात्रै नमो नमः। ज्योत्स्नावै चन्द्ररूपिण्यै शुखावै सततं नमः। कल्याणै प्रणता वृद्ध्यै सिद्ध्यै कुर्मै नमो नमः। नैऋत्यै भूभृतां लक्ष्म्यै शर्वाण्यै नमो नमः। दुर्गा वै दुर्गपारा वै शारा वै सर्वकारिण्यै ख्यात्यै तथैव कृष्णा वै धूम्रा वै सततं नमः। अतिशम्यातिरुद्रा वै नतास्तस्यै नमो नमः। नमो जगत्प्रतिष्ठा वै देव्यै कृत्यै नमो नमः। या देवी सर्वभूतेषु विष्णुमायेति शब्दिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु चेतनित्यविधीयते नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु स्फुधारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु जातिरूपेण संस्थिता
नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। इन्द्रियाणामधिष्ठात्री भूतानां चाखिलेषु जा भूतेषु सततं तस्यै व्याप्तिदेव्यै नमो नमः। चीतिरूपेण या कृष्णम् एतत् व्याप्यस्थिता जगत् नमस्तस्यै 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 नमो नमः। स्तुतासुरैः पूर्वम् अभीष्टसंश्रयात् तथा सुरेन्द्रेण दिनेषु सेविता करतु शानः शुभहेतुरीश्वरी शुभानि भद्राणि विहन्तु चापदः। या सम्प्रतं चोद्धतदैत्यतापित्तैः रश्माभिरीशा च शूरैर्नमस्यते या च स्मिता तस्खनमेव हन्ति न शर्वारपदो भक्तिवृणं ममूर्तिभिः। ऋषिवाच एवं स्तवादियुक्तानां देवानां तत्र पार्वती स्नातुमभ्याययोतो ये जन्यव्यानिपनन्दन सा प्रवृत्यान् शूरान् शुद्भर्भवद्भिस्त्रियतेऽत्र शरीरकोशतश्चा समुद्भूता प्रविच्छिवा स्तोत्रं ममैतत् क्रियते शुम्भदैत्यनिराकृतैः दिव्यैः समेतैः समरे निशुम्भेन पराजितैः शरीरकोशायत्तस्या पार्वत्या निःसृताम्बिका कौशिकीति समस्तेषु ततलोकेषु गीयते। तस्यां विनिर्गतायान्तु कृष्णाभूतशापि पार्वती कालिकेति समाख्याता हिमाचलकृताश्रया। ततो अम्बिकां परं रूपं बिभ्राणां सुमनोहरं ददर्श चण्डमुण्डश्च भृत्तौ शुम्भनिशुम्भयो। ताभ्यां शुम्भाय चख्याता अतीव सुमनोहरा कप्यास्ते स्त्रीमहाराज भाषयन्ति हिमाचलं नैव तादृक्कचिद्रूपं दृष्टं केनचिदुत्तमं ज्ञायतां कप्पशौ देवी गृह्यतं चाशुरेश्वर स्त्रीरत्नमतिचारभङ्गी दोतयन्ति दिशत्तिशा सा तु तिष्ठति द्वैतेन्द्र तां भवान् द्रष्टुमर्हति। यानि रत्नानि मणयो गजस्वादीनि वै प्रभो
त्रैलक्ये तु समस्त्यानि साम्प्रतं भान्ति ते गृहे ऐरावतः समानीतो गजरत्नं पुरन्दरात् पारिजातस्तरुश्चायं तथैव चैस्रवाहय विमानं हंसयुक्तम् एतत्तिष्ठति त्यङ्गने रत्नभूतमिहानीतं यदाशिद्विदुषद्भुतं निधिरेश महापदम समानीतो धनेश्वरात् किञ्चं कृणिं ददौ चाब्धिं मालामम्लानपङ्कजां छत्रं ते वारुणं गेहे काञ्चनस्रावितिष्ठति तथायं शन्दनो वरूय पुराशित प्रजापतिः मृतोरुत्क्रान्तिदा नाम शक्तिरीशतया हृता पाशशलिलराजस्य भ्रातुस्तव परिग्रहे निशुम्भशाब्दिजाताश्च समस्ता रत्नजातयः वह्निरपि ददौ तुभ्यम् अग्निशोचे जुभाषसि एवं दैत्येन्द्ररत्नानि समस्तान्यहितानि ते स्त्रीरत्नमेषा कल्याणे तया कस्म्यान्न गृह्यते। ऋषुवाच निशम्येति वचः शुम्भो स तदा चण्डमुण्डयः प्रेषयामास सुग्रीवं दूतं दिव्या महासुरम् इति चेति च वक्तव्या सा गत्वा वचनान् मम यथा च भेति संपित्ता तथा कार्यं तया लघु स तत्र गत्वा यत्रास्ते शैलदेशे दिशो वने सा देवी तां ततः प्राह श्लक्ष्णं मधुरया गिरा दूत उवाच देवी दैत्येश्वरः शम्भुस्त्रैलोक्ये परमेश्वरः दूतोऽहं प्रेषितस्तेन त्वत्सकाशमिहागतः अव्याहत्याग्रशर्वासु यशदा देवयोनीषु निर्जिताखिलदैत्यारि स जदाह शृणुष्व तत् मम त्रैलोक्यम् अखिलं मम देवावशानुगा यज्ञभागानहं सर्वान् पश्यामि पृथक् पृथक् त्रैलोक्ये वररत्नानि मम वश्यान्न शेषतः तथैव गजरत्नानि ऋत्वा देवेन्द्रवाहनं क्षीरोदमन्थनदभूतम् अश्मरत्नं ममामरै उच्चैस्रवससङ्गं तत् प्रणिपत्य समर्पितं यानि चन्यानि देवेषु गन्धर्वेषु रगेषु च रत्नभूतानि भूतानि तानि वज्यवशो वने स्त्रीरत्नभूतां त्वां देवी लोके मन्यामहे वयं शातमस्मानुपागच्छ यतो रत्नभूयो वयं मां वाममानुजं वापि निशुम्भमुरुविक्रमं भजत्वं चञ्चलापाङ्गी रत्नभूतासि वै यतः परमश्चर्यं अतुलं प्राप्स्यसे मत्परिग्रहात् एतद् बुद्ध्या समालोच्य मत्परिग्रहतां व्रज। ऋषिवाच इत्युक्त्वा स तदा देवी गम्भीरान्तस्मिता जगौ दुर्गा भगवती भद्रा यैदं धारयति जगत्। देव्युवाच सत्यमुक्तं तया नात्र मिथ्या किञ्चित् तयोदितं त्रैलोक्याधिपति शुम्भो निशुम्भश्चापि तादृशः किन्यत्र यत् प्रतिज्ञातं मिथ्या तद् क्रियते कथं श्रूयतामल्पबुद्धिस्त्वात् प्रतिज्ञा जाकृता पुरा यो मां जयति संग्रामे यो मे दत्पं वप्पहति यो मे प्रतिबलो लोके स मे भर्ता भविष्यति तदा गच्छतु शुम्भोऽत्र निशुम्भो वा महासुरः मां जित्वा किञ्चिरेणात्र पाणिं गृह्णातु मे लघु। दूत उवाच अबलिप्त्यासि मयि त्वं
देवी ब्रूहि ममाग्रतः त्रैलोक्ये कः पुमां तिष्ठेत् अग्रे शम्भुनिशुम्भयो अन्येषामपि दैत्यानां सर्वे देवान् वै युधि तिष्ठन्ति सम्मुखे देवी किं पुनस्त्रितमेकिका इन्द्राद्याः सकला देवास्तस्येषाङ्गनसंयुगे संव्यादीनां कथं तेषां स्त्रीप्रयास्यसि सन्मुखम् सात्मं गच्छ मयि वक्ता पार्श्वं शुम्भनिशुम्भयो केशाकर्षणनिर्धृतगौरवा मा गमिष्यसि। देव्युवाच एवमेतद् बली शुम्भो निशुम्भश्चातिवीर्यवान् किं करोमि प्रतिज्ञा मे यदनालोचिता पुरा सात्मं गच्छ मयि उक्तं ते यदेतत् सर्वमादृतः तदा चक्षासुरेन्द्राय स च युक्तं करोतु यत्। ॐ नमश्चण्डिकावै ऋषिवाच इत्ताकर्णवचो देव्या साधूतमर्षपूरितः समाचष्ट समागम्य दैत्यराजाय विस्तरात् तश्च दूतश्च तद्वाक्यम् आकर्णाशुररार्ततः सक्रोधः प्राह दैत्यनाम धीमं धूम्रलोचनं हे धूम्रलोचनाशु त्वं ससैन्यपरिवारितः त्वमानय बलाद्दुष्ट्यां केशाकर्षणव्यूहलां तत्परित्राणदः कश्चित् यदि उत्तिष्ठते परः स हन्तव्यो मरो वापि जक्षुगन्धर्व एव वा। ऋषिवाच तेनाज्ञप्तस्ततः शीघ्रं स दैत्यो धूम्रलोचनः वृतः षष्ट्यासहस्राणाम् असुराणां मृदुतं यजो सा दृष्ट्वा तां ततो देवीं दुहिनाचलसंस्थितां जगादच्चैप्रयाहीति मूलं शम्भुनिशुम्भयो न चेत् प्रत्याद्य भवति मदभर्त्यारमुपश्यति ततो बलान्नयाम्येष केशाकर्षणव्यूहलां। देव्युवाच दैत्यशरेण प्रहितो बलवान् बलसंवृतः बलान्नयसि मामेवं ततः किं ते करमहम्। ऋषिवाच इत्युक्त्वा शोभधावत् तां शुरो धूम्रलोचनः हुङ्कारेणैव तं भस्म सा चकराम्बिका ततः। अत क्रुद्धं महासैन्यम् असुराणां तथाम्बिकां बवर्षशायकैस्तिघ्नैस्तथा शक्तिपरश्चधैः ततो धुत्सटकोपात् कृत्वा नादं शुभैरवं पपातासुरसेनायां सिंहदेव्याः सवाहनः कांश्चित्करप्रहारेण दैत्यानाश्येन चापरान् आक्रान्त्या चाधरेणन्यान् जघान च महासुरान् केषांश्चित् पातयामास नखैकोष्ट्यानि केशरी तथा तलप्रहारेण शिरांसि कृतवान् पृथक् विश्चिन्न बाहुशिरस कृतास्तेन तथा परे पपौ च रुधिरङ्कुश्चात् अन्येषां धृतकेशर स्खनेन तद्बलं शरवं स्खयं नीतं महात्मना तेन केशरिना देव्या बाहुनेनाति कोऽपि न। श्रुत्वा तमशूरं देव्या निहतं धूम्रलोचनं बलं च स्खलितं कृष्णं देवी केशरिना ततः चुकोपदैत्याधिपति शम्भो प्रस्फुरिताधर अज्ञापयामास चतो चण्डमुण्डौ महासुरौ हे चण्ड हे मुण्ड बलैर्बहुलैः परिवारितौ तत्र गच्छत गत्वा च सा समनियतां लघु
केशश्चाकृष्य बद्धा वा यदि वः संशयो युधि तदा शेषाबुधैर्शर्वैरसुरैर्वृणिहन्यतां तस्यां हतायां दुष्ट्यायां सिंहे च विनिपातिते शीघ्रमागम्यतां बद्ध्वा गृहीत्वा तामथाम्बिकाम्। ऋषिवाच अज्ञप्तास्ते ततो दैत्याश्चण्डमुण्डपुरोगमाः चतुरङ्गबलोपेता यदुर्भुत्ततायुधा ददृशुस्ते ततो देवीं विशदास्यां व्यवस्थितां सिंहस्य पुरी शैलेन्द्र शृङ्गे महति काञ्चने ते दृष्ट्वा तां समादातुं रुद्धमञ्च कुरुद्दता आकृष्टचापाशिधरा स्तथन्ने तत्समीपगा ततः कोपाच्चकारच्चै अम्बिका तानरीन् प्रति कोपेन चस्यावदनं मषिवर्णमभुत्तदा भ्रुकुटिकुटिलास्तस्या ललाटफलकादृतं कालीकरालवदना विनिष्क्रन्तासि पाशिनी विचित्रखट्टाङ्गधरा नरमाला विभूषणा दीपचर्मपरिधाना शुष्कमंशातिभैरवा अतिविस्तारवदना जिह्वाललनभीषणा निमग्ना रक्तनयना नादापुरितदिङ्मुखा सा वेगेनाभिपतिता घातयन्ति महासुरान् सैन्ये तत्र सुरारीणां भक्षयत तद्बलम् पार्ष्णिग्राहङ्कुशग्राही योधघण्टा समन्वितां समादावैकहस्तेन मुखे चिष्येपवारणान् तथैव योधं तुरगै रथं सारथिना सह निक्षिप्पभक्तिर्दर्शनैश्चर्वयन्तति एकं जग्राह केशेषु ग्रीवयामथ चापरं पादिनाक्रम्य चैवन्यान् पुरुषन्यामपोथयत् तैर्मुक्तानि च शस्त्राणि महास्त्राणि तथासुरै मुखेन जग्राहरुषा दशनैर्मथितान्नपि बलीनां तद्बलं शरवम् असुराणां महात्मनां मन्मदाभक्षयाश्चन्यान् अन्यश्चां तारयत् तथा अशिना निहताः केचित् खट्टङ्गतारिता जगमुर्विनाशमसुरा गन्ताग्रा विहतास्तथा स्खनेन तद्बलं शर्वम् असुराणां निपातितं दृष्ट्वा चन्द्रो विदुद्राव तां कालीमतिभीषणां शरवर्षे महाभीमै भीमाक्षिं तमहासुरः छादयामास चक्रिश्च मुण्डक्षिप्तैः सहस्रश तानि चक्राण्यनेकानि विषमानानि तन्मुखं भुवर्यथार्कबिम्बानि सुबहूनि घनोदरम् ततो जहासातिरुषा भीमं भैरवनादिनी कालीकरालभक्तान्त दुर्दर्श दशनोज्ज्वला उत्थाय च महासिंहं देवी चण्डमधावत गृहीत्वा चाशकेशेषु शिरस्तेनाशिना छिन्नत् अथ मुण्डपधावत् तां दृष्ट्वा चण्डं निपातितं तमप्पपातयद् भूमौ सा खड्गा विहतं रुषा हतशेषं ततः सैन्यं दृष्ट्वा चण्डं निपातितं मुन्नं च सुमहावीर्यं दिशभेजे भयातुरम् शिरश्चण्डश्च काली च गृहीत्वा मुण्डमेव च प्राह प्रचण्ड्याट्टहास मिश्रमभ्येत्य चण्डिकां मया तवात्र उपहृतौ चण्डमुण्डो महापशु युद्धयज्ञे शयं शुम्भं निशुम्भं च हनिष्यसि। ऋषिवाच तवानितौ ततो दृष्ट्वा चण्डमुण्डो महासुरो उवाच कालीं कल्याणि ललितं चण्डिका वचः यस्यां चण्डं च मुण्डं च गृहीत्वा तमुपागता चामुण्डेति ततो लोके
ख्याता देवी भविष्यसि। ऋषिवाच चण्डे च निहते दैत्ये मुण्डे च विनिपातिते बहुलेषु च सैन्येषु स्खैस्तस्य सुरेश्वरः ततः कोपपराधीनचेता शुम्भप्रतापवान् उद्योगं सर्वसैन्यानां दैत्यनामादिदेशः उद्य सर्वबलैर्दैत्या शरशीतिरुदायुधा कम्बुनां चतुरीशीति निर्यान्तु सबलैर्वृतः कोटिवीर्याणि 15 असुराणां कुलानि वै शतं कुलानि धूम्राणां निर्गच्छन्तु ममाज्ञया कालकादौहार्दामूर्जा कालकेयास्तथासुरा युद्धाय सज्जा निर्यान्तु अज्ञया तरिता मम इत्याज्ञाप्यसुरपति शुम्भो भैरवशासनं निर्जगाम महासैन्य सहस्रैर्बहुभिवृतः आयातं चण्डिका दृष्ट्वा तत्सैन्यम् अतिभीषणं याश्चनै पुरयामास धरणी गगनान्तरं ततः सिंहो महानाद मतीव कृतवान् नृप घण्टाशनेन तान्नादान् अम्बिका चोपबृंहयत् धनुज्जा सिंहघण्टानां शब्दा पुरितदिङ्मुखा निनादैर्भीषणैः काली यज्ञे विस्तारिता नना तं निनादमुपसृत्य दैत्यसैन्यचतुर्दिशं देवी च सिंहस्तथा काली शरशैः परिवारिता एतस्मिन्नन्तरे भूप विनाशाय सुरद्दिशां भवाय मरसिंहानाम् अतिवीर्यबलान्विता ब्रह्मेश गुह विष्णूनां तथेन्द्रस्य च शक्तय शरीरेभ्यो विनिष्क्रम्य सद्रूपैश्चण्डिकां यजु यश्च देवस्य यद्रूपं यथा भूषं वाहनं तद्वदेव हि शक्ति असुरान् यद्धुमाजजौ हंसयुक्तविमानाग्रे साक्ष्यसूत्रकमण्डलो आयता ब्रह्मणः शक्ति ब्रह्माणी सा विधीयते माहेश्वरी वृषारूढ़ा त्रिशूलवरधारिणी महाहिबलया प्राप्त्या चन्द्ररेखारिभूषणा कौमारी शक्तिहस्त्या च मयूरवरवाहना यद्धुमभ्याजयो दैत्यान् अम्बिका गुहरूपिणी तथैव वैष्णवीर्शक्तिर्गरुडोऽपि संस्थिता शङ्खचक्रगदाशारङ्ग खड्गहस्त्याभ्युपायजौ यज्ञवाराहमतुलं रूपं या बिभ्रतो हरे शक्ति शप्याययो तत्र वाराहिं बिभ्रती तनुं नारसिंही नृसिंहस्य बिभ्रती सदृशं वपु प्राप्ता तत्र शटास्केप स्किप्सनक्षत्रसंगति वज्रहस्रा तथैवन्द्री गजराज परिस्थिता प्राप्त्या सहस्रनयना यथा शत्रुस्तथैव सा ततः प्रवृतस्ताविरीशान देवशक्तिभिः हन्यतामसुरास्त्रिज्ञं मम प्रीत्याह चण्डिकां ततो देवी शरीरात्तु विनिष्क्रन्तातिभीषणा चण्डिका शक्तिरत्युग्रा शिवा शतनिनादिनी सा चाह धूम्रजटिलम् ईशानमपराजिता दूतत्वं गच्छ भगवन् पार्श्वं शुम्भनिशुम्भयोः ब्रूहि शम्भुनिशुम्भं च दानवावति गद्भितौ ये चान्ये दानवास्तत्र युद्धाय समुपस्थिताः त्रैलोक्यमिन्द्रो लभतां देवाश्चतुर्हविर्भुज यूयं प्रयात पातालं यदि जीवितुमिच्छत बलाबले पतत चेत् भवन्तु युद्धकाक्षिणः तदा गच्छतु तृप्पन्तु मच्छिवः पशितेन वः यतो नियुक्तदैत्येन तया देव्या शिवः स्वयं शिवदूतीति लोकेऽस्मिन् ततश्चाख्यातिमागता तेऽपि श्रुत्वा वचो देव्या सर्वाख्यातं महासुरा अमर्षपुरिता जगमुर्यतः कात्यायनी स्थिता ततः प्रथममेवाग्रे शरशक्तिष्टवृष्टिभिः
बवर्षुरुद्धतामस्यां स्त्वां देवी ममुरारय शाचतान् प्रहितां वञ्चान् शूलचक्रपरशधान् चिच्छेदलीलया ज्ञातं धनुर्मुक्तिर्महिर्षुभे तस्याग्रहस्तथा काली शूलपातविदारितान् खट्याङ्गप्रथितां शारीन् कुर्वती वचरत्तदा कमण्डलजलास्खेप हतवीर्यान् हतौ यश ब्रह्म्यानि चाकरच्छत्रून् येन येन स्म धावति माहेश्वरी त्रिशूलेन तथा चक्रेण वैष्णवी दैत्यान् जघान कौमारी तथा शक्त्यादिकोपनाम् इन्द्रिकुलिशपातेन शतशो दैत्यदानवा पेतुर्विदारितः प्रत्यां रुधिरोगप्रवर्षिणः तुण्डप्रहारविद्धस्त्या द्रंष्टाग्रस्खतवक्षस बलाह मूर्त्यानपत्यं शक्रेण च विदारितः नखै विदारितांश्चन्यान् भक्षयन्ती महाशुरान् नारसिंही च चाराजौ नादापुर्नदिगम्बरा चण्ड्याट्टहासैरसुरा शिवदत्या विदूषिता पेतु पृथिव्यां पतितां शंसखादात सा तदा इति मातृगणं कुड्ढं मर्दयन्तं महासुरं दृष्ट्वा भूपावैर्विविधैर्नेषु देवारिसैनिकाः पलायनपरान् दृष्ट्वा दैत्यान् मातृगणार्दितान् यद्धुमभ्याजयो क्रुद्धो रक्तबीजमहासुरः रक्तबिन्दुर्यथा भूमौ पतस्तस्य शरीरतः समुत्पतति मेदिन्यां स्तत्प्रमाणस्तदासुरः जुजुधे च गदापाणिर्इन्दशक्त्या महासुरः ततश्चन्दिशवज्रेण रक्तबीजमतारयत् कुलिशेन हतस्याशु तस्य शुश्रावशोणितं समतस्तु ततो योधात् स्तद्रुपास्तत्पराक्रमाः यावन्तः पतितास्तस्य शरीरात् रक्तबिन्दवः तावन्तः पुरुषा याता स्तद्वीर्यबलविक्रमाः ते चापि युयुधुस्तत्र पुरुषा रक्तसम्भवा समगमातिर्भिरत्युग्र शस्त्रपातातिभीषणं पुनश्च वज्रपातेन स्खतमस्य शिरो यदा बवाह रक्तं पुरुषास्ततो यातः सहस्रश वैष्णवी समरे चैन्यं चक्रिणा विजघानः गदया तारयामास ऐन्द्रीतमसुरेश्वरं वैष्णवी चक्रभिन्नश्च रुधिरस्रावसम्भवै सहस्रोऽसु जगद्व्याप्तं तत्प्रमाणैः महासुरैः शक्त्या जघान कौमारी वाराही च तथाशिना माहेश्वरी त्रिशूलेन रक्तबीजं महासुरं स चापि गदया दैत्य सर्व एवाहनद पृथक् मातृकोपशमाविष्टो रक्तबीजो महासुरः तस्याह तस्य बहुधा शक्तिर्शूलादिभिर्भुवि पपात यो वै रक्तौघ स्तेना संयतशोऽसुराः तैश्चासुरासिकशम्भुतैरसुरैः सकलं जगत् व्याप्तमासीत् ततो देवा भयमाजगमुरुत्तपम् तान् विषण्णान् सुरान् दृष्ट्वा चण्डिका प्रहासत्तरा उवाच कालिङ्गि चामुण्डे विस्तरं वदनं कुरु मच्छत्रपातशम्भुतान् रक्तबिन्दुन महासुरान् रक्तबिन्दुः प्रतीच्छत्वं वक्तृणानेनोपेगिता भक्षयन्ति चरणे तदुत्पन्नान् महासुरान् एवमेष स्खयं दैत्यः स्खीनरक्तो गमिष्यति भक्ष्यमानास्तया चोग्रा न च पश्यन्ति चापरे इत्युक्त्वा तां ततो देवी शूलेनाभिजघानतं मुखेन कालिजगृहे रक्तबीजस्य शोणितं ततो स वाजघानात् गदया तत्तचण्डिकां न च स्याविदुनाञ्चक्रे गदापातुलिपिकामपि तस्याः तस्यु देहात्तु बहुशुश्रावशोणितं यदस्तत्तद्वक्त्रेण चामुण्डा सत्सङ्प्रतिच्छति मुखे समुद्गता यस्या रक्तपातान् महासुरा तां शखादात चामुण्डा
पपौ तस्य च शोणितं देवी शूलेन वज्रेण बाणैरशभिर्दृष्टिभिः जघान रक्तबीजं तं चामुण्डापितशोणितं शापपातमहिपृष्ठे शस्त्रसङ्घसमाहतः नीरस्तस्य महीपाल रक्तबीजो महासुरः ततस्ते हर्षमतुलम् अवापुस्त्रिदशानिप तेषां मातृगणो जातो ननर्ता स्मृगमदोद्धतः। राजवाच विचित्रमिदमख्यातं भगवन् भवता मम देवाश्चरितमाहात्म्यं रक्तबीजवधाश्रितं भियस्येच्छामहं श्रोतुं रक्तबीजनिपातिते चकार शम्भो यत्कर्म निशुम्भश्चातिकोपनः। ऋषिवाच चकारकोपमतुलं रक्तबीजनिपातिते शुम्भ्यासुरनिशुम्भं च हतिश्चन्नेषु चाहवे हन्यमानं महासैन्यं विलक्कामर्षमुद्वहन् अभ्यधावन्निशम्भूथ मुख्यासुरसेनया तस्याग्रतस्तथा पृष्ठे पार्श्वयश्च महासुराः छन्दष्टौष्टपुटाकृध्या हन्तं देवीमुपाजयु आजुगां महावीर्य शम्भोऽपि सबलवृतः निहन्तं चण्डिकां कोपात् कृत्वा युध्यन्तुमातृभिः ततो युद्धमतिवासीत् दिव्याशं मनिशुम्भय शरवर्षमतीवोग्रं मेघयरीव वर्षतो चिच्चिदान्तान् शरान् स्तभ्यां चण्डिकां शरत्करै तारयामास चङ्गेषु शस्त्रौघैरसुरेश्वरो निशुम्भो निशितं खड्गं चर्मचादाय सुप्रभम् अतारयत् मूर्ध्निसिंहं दिव्यावाहनमुत्तमं तारिते वाहने देवी खुरप्रेणाशिमुत्तमं निशुम्भस्याशु चिच्चेद चर्मचपत्रचन्द्रकं छिन्ने चर्मणि खड्गे च शक्तिं चिष्येपशोऽसुरः तामपश्चदिधा चक्रे चक्रिणाभिमुखागतां कोपज्ञातनिशुम्भोत शूलं जग्राह दानव आयान्तं मुष्टिपातेन देवी तच्चापचूर्णयत् अविध्यात गदांशोऽपि चिष्येप चण्डिकां प्रति शापि दिव्या त्रिशूलेन भिन्या भस्मतमागता ततः परशुहन्तं तमायान्तं दैत्यपुङ्गवम् आहत्य देवी बाणौ घैरपातयत भूतले तस्मिन्निपातिते भूमौ निशुम्भे भीमविक्रमे भातर्यतीव संक्रुद्ध प्रयतो हन्तुमम्बिकां सारथस्तथा तुच्चै गृहीतपरमायुधै भुजैरश्चाविरतलै व्याप्याशेषं बभो नवः तमायन्तं समालोक्य देवी शङ्खमवादयत् ज्याशबदं चापि धनुश्चकारातीव दुःसहं पुरयामास ककुव निजघण्टाश्वनेन च समस्तदैत्यसैन्यानां तेजवधविधायिना ततः सिंहमहानादैस्तजितेव महामदै पुरयामास गगनङ्गां तथोपदिशो दश तत्कालिसमुत्पत्त गगनं स्खामतारयत् कराभ्यां तन्निनादेन प्राक्ष्मणास्तितिरोहिताः अट्टट्टहासमशिवं शिवदूती चकारः तैः शब्दैरसुरास्त्रेषु शुम्भ कोपं परं यजो दुलातमं तिष्ठतिष्ठेति व्याजहारम्बिका यदा तदा जयतभिहितं देवैराकाशसंस्थितै शुम्भेनागत्तया शक्तिर्मुक्ता जालातिभीषणा आयान्ति वह्निकुटवा सा निरस्तबहुलकया सिंहनादेन शुम्भश्च व्याप्तं लोकत्रयान्तरं निर्घातनिश्चनौ घोरो हीतवानवनीपते शम्भुमुक्ताः शरान् देवी शम्भुस्तत्प्रहितान् शरान् चिच्चेदश शरैरुग्रैः शतशोतसहस्रश ततश्चा चण्डिका क्रुद्ध्या
शूलेना विजगानतं सा तदा विहतो भूमौ मूर्छितो निपपातः। ततो निशुम्भः चेतनामार्तकार्मुकः आजुगान शरीरदेवीं कालीं केशरिणं तथा। पुनश्च कृत्वा बहुनामयूतं धनुजेश्वरः चक्रायुधेन छादयामास चण्डिकां। ततो भगवती क्रुद्धा दुर्गा दुर्गातिनाशिनी चिच्छेद तानि चक्राणि शस्त्रैः तान्। ततो निशुम्भवेगेन गदामादाय चण्डिकाम् अभ्यधावद वै हन्तुं दैत्यसेनासमावृतः। तस्यापतत एवाशु गदां चिच्छेद चण्डिका खड्गेन शितधारेण स च शूलं समाददे। कुलहस्तं समायान्तं निशुम्भमर्मरार्दनं रीदि बिभ्यादशूलेन वेगाविद्धेन चण्डिका। भिन्नश्च तस्य शूलेन हृदया निश्यतो परः महाबल महावीर्य तिष्ठति पुरुषो वदन्। तस्य निष्क्रामतो देवी प्रहस्यशवनत्ततः शीलश्चिच्छेद खड्गेन ततशावपतद भुवि। ततः सिंहश्च खादुग्र दंष्टास्खुन्नशिरोधरान् असुरांस्तथा काली शिवदुती तथा परान्। कौमारी शक्तिर्भिन्ना केचिन्नेषु महासुरा ब्रह्माणि मन्त्रपूतेन त्वन्नान्यनिराकृताः माहेश्वरी त्रिशूलेन भिन्यापेतुस्तथा परे वाराही तुण्डघातेन केचिच्चर्निकृता भुवि। खण्डखण्डं च चक्रेण वैष्णव्या दानवाकृता वज्रेण चन्द्रहस्ताग्र विमुक्तेन तथा परे। केचिद्भिन्नशूरशुरा केचिन्नष्टा महाहवात् भक्षिताश्चापरे काली शिवदुती मृगाधिपैः। ऋषिवाच निशुम्भं निहतं दृष्ट्वा भ्रातरं प्राणसंमितं हन्यमानं बलं चैव शुम्भः क्रुद्धब्रवीद्वचः बलापले पतुष्टे तं मा दुर्गे गर्भमावह। अन्नशाङ्गबलमाश्रित्य युद्धसे याति मानिनी। देव्युवाच एकैवाहं जगत्तत्र द्वितीया काममापरा पश्यता दुष्टमद्येव विश्यन्तो मदविभूतयः। ततः समस्तास्या दिव्यो ब्रह्माणि प्रमुखालयं तस्या दिव्यास्तनोर्जगमुरेकैवासीत्तदाम्बिका। देव्युवाच अहं विभूत्या बहुभिरीहरूपरि यदा स्थिता तत्संहृतं मयिकैव स्थिष्टम्याजु स्थिरो भव। ऋषिवाच ततः प्रभविते युद्धं दिव्या शुम्भस्य चोभय पश्यतां सर्वदेवानाम् असुराणां च दारुणं। शरवर्षैषितैः शस्त्रैस्तथास्त्रैश्चैव दारुणैः तयोर्युद्धम् अभूद्भूय शर्वलोकभयङ्करम्। दिव्यान्नस्त्राणि शतशो मुमुचे यान्नथाम्बिका बभञ्च तानि दैत्येन्द्र सत्प्रतिघातकट्दिभिः मुक्तानि तेन चस्त्राणि दिव्यानि परमेश्वरी बभञ्च लीलवैव हुङ्करच्चारणादिभिः। ततः शरशतैर्देवीम् आच्छादयत शोषुरः सोऽपि तत्कुपिता देवी धनुश्चिच्छेद चेषुवि। छिन्ने धनुषि दैत्येन्द्र तथा शक्तिमथा ददे चिच्छेद देवी चक्रेण तामपश्य करस्थितां। तदखर्गमुपादाय शतचन्दं च भानुमत् अभ्यधावत् तदा देवीं दैत्यानामधिपेश्वरः
तस्यापतत एवाशु खड्गं चिच्छेद चण्डिका धनुर्मुक्तैः शितैर्बाणैश्चार्मचार्ककरावलम् हताश्च शतदा दैत्यश्चिन्नधन्ना विशारथी जग्राहमुद्गरं घोरो अम्बिकानिधनद्दतः चिच्छेदापतस्तस्य मुद्गरं निशितः तथापि स अब्बधावत् त्वां मुष्टिमुद्यम्य वेगवान् स मुष्टिं पातयामास हृदये दैत्यपुङ्गवः देव्यास्तञ्चापि सा देवी तलेनुरस्य तारयत् तलप्रहाराभिहतौ निपपात महीतले स दैत्यराजः सहसा पुनरेव तथोत्थितः उत्पत्तश्च प्रखिज्यच्चै देवीं गगनमाश्रितः तत्रापि सा निराधारा जुजुधे तेन चण्डिका नियुद्धं खेतदा दैत्य चण्डिका च परस्परं चक्रतु प्रथमं सिद्ध मुनि विस्मयकारकं ततो नियुद्धं शुचिरं कृत्वा तेनाम्बिकाशः उत्पात्य भ्रामयामास चिष्केपधरणीतले सक्षिप्तो धरणिं प्राप मुष्टिमुद्यम्य वेगतः अभ्यधावद्दुष्टतमा चण्डिकानिधनेच्छया तमायान्तं ततो देवी सर्वदैत्यजनेश्वरं जगत्यां पातयामास भित्त्वा शूलेन वक्षसि सगतासु पपातोर्भ्यां देवी शूलाग्रवीक्षतः चालयन् सकलां वृत्तिं शावदिदीपां शपद्भतां ततः प्रसन्नमखिलं हते तस्मिन् दुरात्मनि जगत् स्वास्थमतिवाप निर्मलं चावबभन्नवः उत्पाकमेघः शुल्का ये प्रागाशंस्ते समं यजु सारितो मार्गवाहिन्यस्तथा संस्तत्र पातिते ततो देवगणाः सर्वे हर्षनिर्भरमानसा बभुर्निहते तस्मिन् गन्धर्वाललितं यगुः अबाधयंस्तथैवान्ये नन्वितुश्चाप्सरो गणाः बभूपुण्यस्तथा वाता सुप्रभुबुद्धिवाकरः जज्जुल्लुश्चाग्नयः शान्तः शान्तदिग्जनितश्वना ऋषिवाच दिव्याहते तत्र महाशूरेन्द्रे चन्द्राशुरा वह्निपुरोगमास्त्वां कात्यायनीं तुष्टुवरिष्ठलम्भात् विकासि वक्त्रास्तु विकासिताशा देवी प्रपन्नार्ति हरे प्रसीद प्रसीद मातर्जगतोऽखिलस्य प्रसीद विश्वेश्वरी पाहि विश्वं त्वमेश्वरी देवी चराचरस्य आधारभूता जगतस्तमेका महीश्वरूपेण यतस्थितासि अपांस्वरूपस्थितया तवैतत् आप्यार्यते कृष्णं मलङ्गवीर्ये त्वं वैष्णवीर्शक्तिरनन्तवीर्या विश्वस्य बीजं परमासि माया सम्मोहितं देवि समस्तमेतत् त्वं वै प्रसन्या भुवि मुक्तिर्हेतुः विद्या समस्यास्तव देवि भेदा स्त्रियः समस्याः सकला जगत्सु त्वैकया पूरितं मम वैतत् का ते स्तुतिः स्तव्यपरा परोक्ति सर्वभूता यदा देवी स्वर्गमुक्तिप्रदायिनी त्वं स्तुतास्तुतये का वा भवन्तु परमुक्तयः सर्वस्य बुद्धिरूपेण जनशरीरे संस्थिते स्वर्गार्पवर्गदे देवी
नारायणी नमस्तुते। कलाकष्ट्यादिरूपेण परिणामप्रदायिनी विश्वस्यो परतौ शक्ति नारायणी नमस्तुते। सर्वमङ्गलमङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमस्तुते। सृष्टिस्थितिविनाशानां शक्तिभूते सनातनी गुणाश्रये गुणमये नारायणी नमस्तुते। शरणागतदीनार्थ परित्राणपरायणे सर्वस्यार्तिहरे देवी नारायणी नमस्तुते। हंसयुक्तविमानस्ते ब्रह्माणी रूपधारिणी कौशाम्बस्खरिके देवी नारायणी नमस्तुते। त्रिशूलचन्द्राधिधरे महावृषभवाहिनी माहेश्वरी स्वरूपेण नारायणी नमस्तुते। मयूरकुक्कुटवृते महाशक्तिधरे नघे कौमारीरूपसंस्थाने नारायणी नमस्तुते। शङ्खचक्रगदाशारङ्ग गृहीत परमायुधे प्रसीद वैष्णवीरूपे नारायणी नमस्तुते। गृहीतग्रमहाचक्रे दंष्ट्रोद्धितवसुन्धरे वराहरूपिणी शिवे नारायणी नमस्तुते। नृसिंहरूपेणोग्रेण हन्तुं दैत्यान् कृतदमे त्रैलोक्यत्राणसहिते नारायणी नमस्तुते। किरीटिनि महावज्रे सहस्रनयनोज्ज्वले वृत्तप्राणहरे चन्द्री नारायणी नमस्तुते। शिवदूतीश्वरूपेण हतदैत्यमहाबले घोररूपे महारावे नारायणी नमस्तुते। दंष्ट्राकरालवदने क्षीरमालाविभूषणे चामुण्डे मुण्डमथने नारायणी नमस्तुते। लक्ष्मी लज्जे महाविद्ये श्रद्धे पुष्टिष्वधे ध्रुवे महारात्रि महामाये नारायणी नमस्तुते। मेधे सरस्वती वरे भूतिबाभ्रवितामसि नियते त्वं प्रसीदेशे नारायणी नमस्तुते। सर्वस्वरूपे सर्वेशे सर्वशक्तिसमन्विते भयभस्त्राहि नो देवी दुर्गे देवी नमस्तुते। एतत्ते वदनं सौम्यं लोचनत्रयभूषितं पातु न सर्वभूतेभ्यः कात्यायनी नमस्तुते। ज्वालाकरालमत्युग्रम् अशेषासुरसूदनं त्रिशूलं पातु नो भीतेर्भद्रकाली नमस्तुते। हीनस्ति दैत्यतेजांसि श्वनेनापुर्यया जगत् सा घण्टा पातु नो देवी पापेभ्यो न सुतानिव। असुरासिगे वशापङ्क चर्चितस्ते करोज्जलः शुभाय खर्गो भवतु चण्डिके त्वां नता वयम्। रोगान् शेषान् पहंसि दुष्ट्या रुष्ट्या तु कामान् सकलान् अभीष्ट्यान् तमाश्रितानां न विपन्यराणां तमाश्रिता झस्रयतां प्रयान्ति। एतद् कृतं यत् कदनं तयाद्य धर्मदिशां देवी महासुराणां रूपऋणेकैर्बहुधात्ममुष्टिं कृताम्बिके तत् प्रकरोति कन्या। विद्यासु शास्त्रेषु विवेकदीपेषु अध्येषु वाक्येषु चकातदन्या ममत्तगर्तेति महायन्धकारे बिभ्रामयते तदतीव विश्वम्। रक्ष्यांसि यत्रोग्रविशाश्च नागा यत्रारयो दस्युबलानि यत्र दावानलो यत्र तथावधि मध्ये तत्र स्थिता त्वं परिपासि विश्वम्।
विश्वेश्वरी त्वं परिपासि विश्वं विश्वात्मिका धारयसीति विश्वं विश्वेश बन्धा भवती भवन्ति विश्वाश्रया ये तयि भक्तिनम्रा देवी प्रसीद परिपालय नौरिभीते नित्यं यथासुरवधादुनैव सद्य पापानि सर्वजगतांश्च समग्नयासु उत्पाकपाकजनितांश्च महोपसर्गान् प्रणतानां प्रसीद त्वं देवी विश्वार्तिहारिणी त्रैलोक्यवासिनामिड्डे लोकानां वरदा भव। दिव्युवाच वरदाहं सुरगणा वरं यं मनसीच्छत तं वृणुद्धं प्रयच्छामि जगतामुपकारकं। देवाऊचु सर्वबाधाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तया कार्यम् अस्मद्वैरिविनाशनं। दिव्युवाच वैवस्वते यन्तरे प्राप्ते अष्टाविंशतिमे युगे शुम्भो निशुम्भश्चैवान्यान् व्युत्पत्स्येते महासुरौ। नन्दगोपगृहे जाता यशोदा गर्भसम्भवा ततस्थो नाशयिष्यामि विन्ध्याचलनिवासिनी। पुनरपतिरौद्रेण रूपेण पृथिवीतले अवतीर्य हनिष्यामि वैप्रचित्तांशु दानवान् भक्षयन्त्याश्च तानुग्रान् वैप्रचित्तान् महासुरान्। रक्ता दन्ता भविष्यन्ति दारिमी कुसुमोपमा। ततो मां देवताः सर्गे मर्तलोके च मानवा स्तुवन्तो व्याहरिष्यन्ति सततं रक्तदन्तिकां। भूयश्च शतवार्षिक्या मनां विष्टा मनम्बसि मुनिभिः संस्तुता भूमौ सम्भविष्याम्यो निजा। ततश्चतेन नेत्राणां निरक्षिषामि जन्मनिन् कीर्तयिष्यन्ति मनुजा शताक्षिमीति मां ततः। ततोऽखिलं लोकमात्मदेहसमुद्भवै भरिष्यामि सुरा शाकैरावृष्टे तानधारकै। शाकम्भरीति विख्यातिं तदा यस्यामहं भुवि तत्रैव च वदिष्यामि दुर्गमाख्यां महासुरं। दुर्गादेवीति विख्यातं तन्मे नाम भविष्यति। पुनश्चाहं यदा भीमं रूपं कृत्वा हिमाचले रक्षां शिखयिष्यामि मुनीनां त्राणकारणात्। तदा मां मुनयः सर्वे दर्शन्त्यानम्रमूर्तयः। भीमादेवीति विख्यातं तन्मे नाम भविष्यति। यदारुणाक्षस्त्रैलोक्ये सर्वबाधां करिष्यति तदाहं भ्रामरं रूपं कृत्वा संस्केय षट्पदं। त्रैलोक्यस्य हितार्थाय वदिष्यामि महासुरं। भ्रामरीति च मां लोकास्तदा तुष्यन्ति सर्वतः। इत्थं यदा यदा बाधा दानवत्था भविष्यति तदा तदावतीर्याहं करिष्यामि संशयम्। ॐ नमश्चण्डिकावै। ॐ नमश्चण्डिकावै। ॐ नमश्चण्डिकावै। कीलस्तवः। ॐ नमश्चण्डिकावै। मार्कण्डेय उवाच
विशुद्धज्ञानदेहाय त्रिवेदी दिव्यचक्षुषे श्रेयप्राप्तिनिमित्ताय नमः सौमार्दधारिणे सर्वमेतद्विजानीयान् मन्त्राणामपि कीलकं सौविष्खेमवाप्नोति सततं जप तत्परः सिद्धन्तु चटनादीनि कर्माणि सकलान्नपि एतेन स्तुवतां देवीं स्तोत्रवृन्देन भक्तितः न मन्त्रो नौषधं तस्य न किञ्चिदपि विद्यते विना जपेन सिद्ध्यतु सर्वमुच्चाटनादिकं समग्रान्नपि शेत्स्यन्ति लोकशङ्कामिमामहरः कृत्वा निमन्त्रयामास सर्वमेदमिदं शुभं स्तोत्रं वै चण्डिकायास्तु तच्च गुज्जं चकारश समापनति सुपुण्येन तां यथा वह्निमन्त्रिणां सौविष्खेमवाप्नोति सर्वमेव न संशय कृष्णायां वा चतुर्दश्याम् अष्टम्यां वा समाहितः ददाति प्रतिगृह्णाति नन्नथैषा प्रसीदति इत्थं रूपेण कीलेन महादेवेन कीलितं यो निष्कीलां विधावैनां चण्डीं जपति नित्यश सा सिद्ध्य सा गणशोथ गन्धर्वो जायते ध्रुवं न चैवापाटवं तस्य भयं कापि न जायते नापमृत्युवशं याति मृते च मोक्षमाप्नुयात् ज्ञात्वा प्रारब्ध कुर्वीत् झकुर्वान् विनश्यति ततो ज्ञातैव सम्पूर्णमिदं प्रारभते बुधै सौभाग्यादि यत्किञ्चित् दृश्यते ललनाजने तत्सर्वं तत्प्रसादेन तेन जपमिदं शुभं शनैस्तु जप्यमानेऽस्मिन् स्तोत्रे सम्पत्तिरुच्चकै भवत्येव समग्रापि ततः प्रारब्धमेव तत् वैश्चर्यं तत्प्रसादेन सौभाग्यारोग्यमेव च शत्रुहानि परो मोक्ष स्थियते सा न किंजनैः चण्डिकां हृदयेनापि यस्मरेत् सततं नरः हृद्यं कामवाप्नोति रीरि देवी सदा वसेत् अग्रतो मुङ्महादेवकृतं किलकवारणं निष्कीलं च तथा कृत्वा पठितव्यं समाहितैः इति किलकस्तव समाप्तः।